श्रीमद्रामायणे वाल्मीकीये आदिकाव्ये उत्तरकाण्डे एकादशः सर्गः। रावणस्य लङ्काप्राप्तिः। सुमालीवरलब्धांस्तु ज्ञात्वा चैतान् निशाचरान् उदतिष्ठद्भयं त्यक्त्वा सानुगः सरसातलात्। मारीचश्च प्रहस्तश्च विरूपाक्षो महोदरः उदतिष्ठन् सुसंरब्धाः सचिवास्तस्य रक्षसः। सुमाली सचिवैः सार्धं वृतो राक्षसपुङ्गवैः अभिगम्य दशग्रीवं परिष्वज्येदमब्रवीत्। दिष्ट्या ते वत्स सम्प्राप्तः चिन्तितोऽयं मनोरथः यस्त्वं त्रिभुवनश्रेष्ठाल्लब्धवान् वरमुत्तमम्। यत्कृते च वयं लङ्कां त्यक्त्वा याता रसातलं तद्गतं नो महाबाहो महद्विष्णुकृतं भयम्। असकृत् तद्भयात् भीताः परित्यज्य स्वमालयं विद्रुताः सहिताः सर्वे प्रविष्टाः स्म रसातलम्। अस्मदीया च लङ्केयं नगरी राक्षसोचिता निवेशिता तव भ्रात्रा धनाध्यक्षेण धीमता। यदि नामात्र शक्यं स्यात् साम्नादानेन वानघा तरसा वा महाबाहो प्रत्यानेतुं कृतं भवेत्। त्वं तु लङ्केश्वरस्तात भविष्यसि न संशयः त्वया राक्षसवंशोऽयं निमग्नोऽपि समुद्धृतः। सर्वेषां नः प्रभुश्चैव भविष्यसि महाबला अथाब्रवीद्दशग्रीवः मातामहमुपस्थितम्। वित्तेशो गुरुरस्माकं नार्हसे वक्तुमीदृशं साम्नापि राक्षसेन्द्रेण प्रत्याख्यातो गरीयसा। किञ्चिन्नाह तदा रक्षः ज्ञात्वा तस्य चिकीर्षितं कस्यचित्वथ कालस्य वसन्तं रावणं ततः। उक्तवन्तं तथा वाक्यं दशग्रीवं निशाचरः प्रहस्तः प्रसृतं वाक्यम् इदमाह सकारणम्। दशग्रीव महाबाहो नार्हस्त्वं वक्तुमीदृशं सौभ्रात्रं नास्ति शूराणां शृणु चेदं वचो मम। अदितिश्च दितिश्चैव भगिन्यौ सहिते हिते भार्ये परमरूपिण्यौ कश्यपस्य प्रजापतेः। अदितिर्जनयामास देवांस्त्रिभुवनेश्वरान् दितिस्त्वजनयत् पुत्रान् कश्यपस्यात्मसम्भवान्। दैत्यानां किल धर्मज्ञा पुरीयं सवनार्णवा सपर्वता महीवीरा ते भवन् प्रभविष्णवः। निहत्यतांस्तु समरे विष्णुना प्रभविष्णुना देवानां वशमानीतं त्रैलोक्यमिदमव्ययम्। नैतदेको भवानेव
करिष्यति विपर्ययम् सुरासुरैराचरितं तत्कुरुष्व वचो मम। एवमुक्तो दशग्रीवः प्रहृष्टेनान्तरात्मना चिन्तयित्वा मुहूर्तं वै बाढमित्येव सोऽब्रवीत्। स तु तेनैव हर्षेण तस्मिन्नः निवीर्यवान् वनं गतो दशग्रीवः सह तैः क्षणदाचरैः। त्रिकूटस्थः स तु तदा दशग्रीवो निशाचरः प्रेषयामास दूत्येन प्रहस्तं वाक्यकोविदम्। प्रहस्त शीघ्रं गच्छ त्वं ब्रूहि नैरृतपुङ्गवं वचसा मम वित्तेशं सामपूर्वमिदं वचः। इयं लङ्कापुरी राजन् राक्षसानां महात्मनां त्वया निवेशिता सौम्या नैतद्युक्तं तवानघा। तद्भवान् यदि नो ह्यद्य दद्यादतुलविक्रमा कृता भवेन्मम प्रीतिः धर्मश्चैवानुपालितः। स तु गत्वा पुरीं लङ्कां धनदेन सुरक्षिताम् अब्रवीत् परमोदारं वित्तपालमिदं वचः। प्रेषितोऽहं तव भ्रात्रा दशग्रीवेण सूरता त्वत्समीपं महाबाहो सर्वशस्त्रभृतां वरा। तच्छ्रूयतां महाप्राज्ञा सर्वशास्त्रविशारदा वचनं मम वित्तेश यद्ब्रवीति दशाननः। इयं किल पुरी रम्या सुमालिप्रमुखैः पुरा भुक्तपूर्वा विशालाक्षा राक्षसैर्भीमविक्रमैः। तेन विज्ञाप्यते सोऽयं साम्प्रतं विश्रवात्मजा तदेषा दीयतां ताता याचतस्तस्य सामतः। प्रहस्तादभिसंसृत्य देवो वैश्रवणो वचः प्रत्युवाच प्रहस्तं तं वाक्यं वाक्यविशारदः। दत्ता ममेयं पित्रा तु लङ्का शून्या निशाचरैः निवेशिता च मे यक्षैः दानमानादिभिर्गुणैः। ब्रूहि गच्छ दशग्रीवं पुरं राज्यं च यन्मम तवाप्येतन्महाबाहो भुङ्क्ष्व राज्यमकण्टकम्। अविभक्तं त्वया सार्धं राज्यं यच्चापि मे वसु। एवमुक्त्वा धनाध्यक्षः जगाम पितुरन्तिकम्। अभिवाद्य गुरुं प्राह रावणस्य यदीप्सितं एष तात दशग्रीवः दूतं प्रेषितवान् मम। दीयतां नगरी लङ्का पूर्वं रक्षो गणोषिता मयात्र यदनुष्ठेयं तन्ममाचक्ष्वसूरता। ब्रह्मर्षिस्त्वेव मुक्तोऽसौ विश्रवामुनिपुङ्गवः प्राञ्जलिं धनदं प्राह शृणु पुत्रवचो मम। दशग्रीवो महाबाहुः उक्तवान् मम सन्निधौ मया निर्भर्त्सितश्चासीत् बहुशोक्तः सुदुर्मतिः। सक्रोधेन मया चोक्तः ध्वंसते च पुनः पुनः
श्रेयोभियुक्तं धर्म्यं च शृणु पुत्रवचो मम। वरप्रदानात् सम्मूढः मान्यान् स दुर्मतिः न वेत्ति मम शापाच्च प्रकृतिं दारुणां गतः। तस्माद् गच्छ महाबाहो कैलासं धरणीधरं निवेशय निवासार्थं त्यक्त्वा लङ्कां सहानुगः। तत्र मन्दाकिनी रम्या नदीनाम् उत्तमा नदी काञ्चनैः सूर्यसङ्काशैः पङ्कजैः संवृतोदका। कुमुदैरुत्पलैश्चैव तथान्यैश्च सुगन्धिभिः तत्र देवाः सगन्धर्वाः साप्सरोरगकिन्नराः विहारशीलाः सततं रमन्ते सर्वदाश्रिताः। न हि क्षमं तवानेन वैरं धनदा रक्षसा जानीषे ह्यधानेन लब्धः परमको वरः। एवमुक्तो गृहीत्वाशु तद्वचः पितृगौरवात् सदारपुत्रः सामात्यः स वाहनधनो गतः। प्रहस्तोऽथ दशग्रीवं गत्वा वचनमब्रवीत् प्रहृष्टात्मा महात्मानं सहामात्यं सहानुजम्। शून्यासा नगरी लङ्का त्यक्त्वैनां धनदो गतः प्रविश्यतां सहास्माभिः स्वधर्मं प्रतिपालय। एवमुक्तो दशग्रीवः प्रहस्तेन महाबलः विवेश नगरीं लङ्कां भ्रातृभिः सबलानुगैः। धनदेन परित्यक्तां सुविभक्तमहापथाम् आरुरोह स देवारिः स्वर्गं देवाधिपो यथा। स चाभिषिक्तः क्षणदाचरैस्तदा निवेशयामास पुरीं दशाननः। निकामपूर्णा च बभूव सा पुरी निशाचरैर्नीलबलाः कोपमैः। धनेश्वरस्त्वथ पितृवाक्यगौरवात् न्यवेशयच्छसि विमले गिरौ पुरीं स्वलङ्कृतैर्भवनवरैर्विभूषिताम् पुरन्दरस्वरिव तदामरावतीम्। इति आर्षे श्रीमद्रामायणे वाल्मीकीये आदिकाव्ये उत्तरकाण्डे 11 सर्गः।